ं शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ ॐिन्ध्याव्यक्तरूपाय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ समस्तजगदाधारमूर्तये नमः ॐ ब्रह्मणे नमः ॐ भवसिन्धुतारकाय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि गुरवे नमः ॐ स्वदेशिकाय नमः ॐ अनन्दाय नमः ॐ शिवाय नमः ॐ नाय नमः ॐ देशिकाय नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि श्रीदेशिकेन्द्राय नमः ॐ परमात्मने नमः ॐ विश्वेश्वराय नमः ॐ साक्षात्तारकब्रह्मणे नम ॐ अज्ञानग्रासकाय नम ॐ भवरोगविनाशिने नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ गुणरूपविहीनाय नम ॐ मायाभ्रान्तिविमोचकाय नम ॐ गरुडो नम ॐ सद्गुरुभ्यो नमः स्मै नमः ॐ जगदे नम ॐ शक्तिप्रभानन्द शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ ब्रह्मविष्णुशिवात्मगाय नम ॐ सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजाय नम ॐ वेदान्तार्थप्रवक्त्रे नमः ॐ सर्वसम्पत्तये नम ॐ सर्वोद्धारकाय नमः ॐ श्रीगुरवे नमः ॐ सद्गुरुं तं नमामि ॐ विष्णवे नमः ॐ देवाय नम ॐ महेश्वराय नम ॐ परब्रह्मणे नमः ॐ अज्ञानतिमिरान्धस्य चक्षुरुन्मीलकाय नम ॐ मण्डलाकाराय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ चराचरव्याप्ताय नमः ॐ स्थावरजङ्गमव्याप्ताय नम ॐ चिन्मयाय नम ॐ सर्वं व्यापिताय नम ॐ स्वात्मानं शिवमालोकिताय नम ॐ चैतन्याय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ शाश्वताय नम ॐ शान्ताय नमः ॐ व्योमादिदाय नम ॐ निरञ्जनाय नमः ॐ िन्दुकलादीदाय नमः ॐ निर्मलाय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ जङ्गमाय नमः ॐ स्थिराय नमः ॐ सर्वजगद्व्याभिने नमः ॐ पित्रे नमः ॐ मात्रे नमः ॐ बन्धवे नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ देवदाय नमः ॐ संसारमोहनाशाय नमः ॐ जगत्सत्यसत्त्वाय नमः ॐ जगद्भानप्रकाशाय नम ॐ जगन्नन्दिदानन्दाय नमः ॐ सर्वस्थिदये नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ सर्वं भानरूपद भानरूपदभास्वदे नम ॐ चित्तजैत्यादिकतत्त्वदर्शिताय नमः ॐ जाग्रत्स्वप्न सुषुप्त्यादिदर्शिताय नम ॐ विश्वज्ञानाय नम ॐ विश्वाभिन्नभेदृष्ट्यै नम ॐ सदैवय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ अनन्यभावभावाय नम ॐ कारणरूपाय नम ॐ कार्यरूपेण भास्वदे ॐ कार्यकारणरूपाय नम ॐ विश्वाभिन्नाय नम ॐ ज्ञानशक्तिसमारूढ तत्त्वमाला नम ॐ शक्तिप्रभानन्द नमा। शक्ति तं नमामि ॐ भुक्तिमुक्तिप्रदात्रे नम ॐ अनेकजन्म सम्प्राप्तकर्मबन्धविदाहिने ॐ ज्ञानानलप्रभावाय नमः भवसिन्धुशोषणपादोदगाय नमः ॐ क्षरसम्पददीपकपादोदगाय नमः ॐ सर्वाधिगतत्त्वाय नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ सर्वाधिगतपसे नम ॐ सर्वाधिगज्ञानाय नमः ॐ मन्नाधाय नमः ॐ श्रीजगन्नाधाय नमः मद्गुरवे नमः ॐ श्री श्रीजगद्गुरवे नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ ममात्मने नमः ॐ सर्वभूतात्मने नमः ॐ आदिगुरवे नमः अनादिगुरवे नमः ॐ परमदैवताय नमः ॐ समन्त्राय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ विषमे समुपस्थित परबन्धवे नमः सकल धर्मात्मने नमः गुरुमध्ये स्थित विश्वस्मै नम ॐ विश्वमध्ये स्थित गुरवे ॐ विश्वानन्य गुरवे नम ॐ दिग्मोहभ्रान्तचेदस पन्थासन्दर्शिताय नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ परागङ्गायै नम ॐ ज्ञानग्रस्तप्राणिनां चिकित्सकाय नम ॐ विद्यास्वरूपाय नम ॐ भगवते ॐ जगदाम्भेदवे नमः संसारार्णव ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ सर्वविद्यानां विभवे नम ॐ शम्भवे नम ॐ वाक्मनोदीदगोचरपदद्वन्द्वाय गोचर नमः ॐ श्वेदरक्तप्रभाभिन्नपदद्वन्द्वाय नम ॐ शिवशक्त्यात्मगपदद्वन्द्वाय नम ॐ गुरुपदद्वन्द्वाय नम ॐ शक्तिप्रभानन्द तं नमामि ॐ परं गुरुपदद्वन्द्वाय नम ॐ गुणादिताय नम ॐ अरूपाय नम ॐ अत्रिनेत्रशिवाय नमः ॐ द्विबाहुहरये नम ॐतुर्वदनब्रह्मणे नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ गुरुचक्रवर्तिने नमः ॐ विश्वस्थितिप्रलयनाडकनित्यसाक्षिणे नम ॐ ब्रह्मविष्णुशिवादि सर्वेभ्य कृपाप्रसादाय नमः ॐ श्रीमते नमः ॐ परब्रह्मगुरवे नमः ्रह्मानन्दाय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ परमसुखदाय नमः ॐ केवलाय नमः ॐ ज्ञानमूर्तये नमः ॐ द्वन्द्वातीदाय नमः ॐ गगनसदृशाय नम ॐ तत्त्वमस्यादिलक्ष्याय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ नित्याय नमः ॐ विमलाय नम ॐ अचलाय नम ॐ सर्वधी सर्वधिसाक्षिभूताय नम ॐ भावादिदाय नम ॐ त्रिगुणरहिदाय नमः ॐ शक्तिप्रभानन्द शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ सिंहासने संस्थिताय नम ॐ दिव्यमूर्तये नम ॐ चन्द्रकलाप्रकाशाय नमः ॐ सदे नमः ॐ चिदे ॐ सुखाय नमः ॐ शक्तिप्रभानन्द शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ भीष्टवरं दधानाय नमः ॐ श्वेदाम्बराय नमः ॐ श्वेदविलेपपुष्पाय नमः ॐ मुक्ताविभूषाय नम ॐ मुदिदाय नमः ॐ द्विनेत्राय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ मन्दस्मिदाय नमः ॐ पूर्णकृपानिधानाय नमः ॐ ज्ञानस्वरूपाय नम ॐ निजभावयुक्ताय नम ॐ आनन्दाय नम ॐ आनन्दकराय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ प्रसन्नाय नमः ॐ गीन्द्रमीड्याय नमः ॐ भवरोगवैद्याय नमः ॐ श्रीमद्गुरवे नमः ॐ संसारहालाहलमोहशान्तिरविन्दाय नमः ॐ सृष्टिस्थिति ध्वं सनिग्रहानुग्रहात्मगाय नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ पञ्चविधकृत्य शश्वद्भास्वदे ारदावकालानलपादाब्जाय नमः ॐ ब्रह्मरन्ध्रे स्थिताम्भोजमध्यस्थाय नमः ॐ सहस्रदलमण्डलमध्य गाय नमः ॐ हंस पार्श्वत्रिगोणमध्य नमः ॐ शुद्धाय नमः ॐ शक्तिप्रभानन्द तं नमामि ॐ निराभासाय नम ॐ निराकाराय नमः नित्यबोधाय नमः ॐ चिदानन्दाय नमः ब्रह्मगुरवे नमः सकलभुवनसृष्ट्यै नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ कल्पिताशेषसृष्ट्यै नम ॐ निखिलनिगमदृष्ट्यै नम ॐ सत्पदार्थैकदृष्ट्यै नम ॐ सद्गणपरमेष्ट्यै नमः ॐ मेष्ट्यै नमः ॐ मोक्षमार्गैकदृष्ट्यै नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ सकलभुवनरङ्गस्थापनास्तम्भयष्ट्यै नमः ॐ सकरुणरसवृष्ट्यै नमः ॐ तत्त्वमालासमष्ट्यै नमः ॐ सकलसमयसृष्ट्यै नमः ॐ सच्चिदानन्ददृष्ट्यै नमः ॐ शिवमस्मै नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ विजनाय नमः ॐ पाशाष्टगच्छेत्रे नमः ॐ सम्यगानन्दजनगाय नमः ॐ प्रभवे नमः ॐ देवगुलेशानाय नमः ॐ स्वामिने नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ राजकुलेश्वराय नमः ॐ मुनिपन्नकसुरशापसंत्रात्रे नमः ॐ कालमृत्युभय नमः ॐ आत्मा रामाय ॐ ब्रह्मस्तम्भपर्यन्ताय नमः ॐ परमात्मस्वरूपगाय नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ स्थावराय नमः जगन्मयाय नमः ॐ सच्चिदानन्दाय नम ॐ पूर्णाय नमः ॐ स्वात्मसंस्थिताय नम ॐ परात्परदराय नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ओमानन्दकारकाय नमः ॐ ओम हृदयाकाशमध्यस्थाय नमः ॐ शुद्धस्फटिकसन्निभाय नमः स्फटिगे स्फटिगाय नमः ॐ दर्पणे दर्पणाय नम ॐ आत्मनिजिदागाराय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ अङ्गुष्ठमात्राय नम ॐ पुरुषाय नम ॐ हृदि स्फुरच्चिन्मयाय नम ॐ अजाय नमः ॐ ममराय नमः निधनाय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि विकाराय नमः ॐ मणीयसे नमः ॐ महतो महीयसे नमः ॐ पूर्वाय नमः ॐ पराय नमः ॐ स्वयं ज्योतिषे नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि निरामयाय नमः ॐ विरजाय नमः ॐ परमप्रकाशाय नमः ॐ ध्रुवाय नमः ॐ मगोचराय नमः ॐ अगम्याय नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि नामरूपविवर्जिताय नमः ॐ निशब्दाय नमः ॐ स्वभावाद्ब्रह्मणे नमः ॐ ज्ञानवैराग्यमैश्वर्यं यशश्रीसमुदाहृदाय नम ॐ षड्गुणैश्वर्ययुक्ताय नम ॐ येदागिने नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ निःस्पृहाय नम ॐ चिन्तासूयादिवर्जिताय नम ॐ बाल्यभावेन भास्वदे ॐ ब्रह्मज्ञानिने नमः ॐ ीरागाय नमः ॐ मुनये नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ न्तवासिने नमः ॐ गुरुर्विष्णवे नमः ॐ सत्वमयाय नमः ॐ राजसाय नमः ॐ चतुराननाय नमः ॐ तामसाय नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ रुद्ररूपाय नम ॐ ॐ अवदिने नमः ॐ हन्द्रे हन्द्रें नित्ययुक्ताश्रयाय सर्वाय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ वेदकृते ॐ सर्ववेदकृते ॐ स्वपरज्ञानदात्रे नमः ॐ ईश्वरगुरवे नमः महागुरवे नमः मोहादिरहिताय नम ॐ शक्तिप्रभानन्द शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ नित्यतृप्ताय नम ॐ निराश्रयाय नमः ॐ त्रिणीकृत त्रिणीकृतब्रह्मविष्णुवैभवाय नमः ॐ परमगुरवे ॐ सर्वकालविदेशेषु स्वतन्त्राय नमः निश्चलाय नम ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ सुखिने नमः ॐ अखण्डैगरसा स्वादतृप्ताय नम ॐ द्वैदाद्वैतविनिर्मुक्ताय नम ॐ स्वानुभूतिप्रकाशवदे अज्ञानान्धतमश्चेत्रे नम ॐ मनप्रसन्नदर्शनमात्राय नमः ॐ शक्तिप्रभानन्द शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ मनस स्वयं धृदि भूदाय नमः ॐ मनस स्वयं शान्तिभूताय नमः ॐ योगिनां सिद्धिजालं समालोक्य समालोक्यतुच्छाकार मनोवृत्यै नमः ॐ मन्द्रवादिनां सिद्धिजालं समालोक्य समालोक्यतुच्छाकार मनोवृत्यै नमः ॐ स्त्रीगणकमोहघ्नाय नमः उत्कटसंसारसागरोत्तारणक्षमाय नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ संशयक्षेत्रे नमः ॐ दैवाय नमः ॐ अव्ययाय नमः ॐ मेघतत्त्वाय नमः ॐ सहजसमरसाय नमः ॐ सद्गुरवे नमः ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ सत्याय नमः ॐ चिदात्मगाय नमः ॐ नव्याय नमः ॐ भव्याय नमः ॐ परात्पराय नमः ॐ बुद्धाय नमः ॐ सद्गुरुं तं नमामि गुरुशेखराय नमः ॐ सच्चिदानन्दरूपाय नमः व्यापिने नमः श्रीगुरुनाथाय नमः प्रकाशानन्दमूर्तये नमः ॐ सत्यानन्दस्वरूपाय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ बोधैकसुखकारिणे नमः वेदान्तवेद्याय नम ॐ बुद्धिसाक्षिणे नम ॐ विद्यावतारसंसिद्ध्यै स्वीकृतानेकविग्रहाय नमः य नमः नवरूपाय नम ॐ शक्तिप्रभानन्दसद्गुरुं तं नमामि ॐ परमार्थैकरूपिणे नमः सर्वाज्ञानतमो भेदभानवे नमः चित्खनाय नम ॐ स्वतन्त्राय नमः ॐ दयाक्लप्तविग्रहाय नमः ॐ शिवात्मने नमः सद्गुरुं तं नमामि ॐ भक्तानां परतन्त्राय नम ॐ भव्यानां भव्यरूपिणे नम ॐ विवेकिनां विवेकाय नमः ॐ विमर्शिनां विमर्शाय नमः ॐ प्रकाशिनां प्रकाशाय नमः ॐ ज्ञानिनां ज्ञानरूपिणे नमः ॐ शक्तिप्रभानन्द सद्गुरुं तं नमामि ॐ परमानन्दाय नमः आनन्दविग्रहाय नमः ॐ सहजानन्दरूपिणे नमः अमृतवचे नमः ॐ संसारविषहन्द्रे नमः ॐ सर्वतन्त्रस्वतन्त्राय शक्तिप्रभानन्द सद्गुरुं तं नमामि

ॐ भक्तकार्यैकसिंहाय नमः ॐ चित्सुखात्मने नमः ॐ एकाक्षरप्रदात्रे नमः ॐ सदात्मरूपाय नमः ज्ञानप्रभाप्रदानाय नमः शक्तिप्रभानन्द सद्गुरुं तं नमः